द्वितीयस्कन्धनामानि ज्ञानसाधनलीला श्रोतव्यः सकलागमैः कीर्तितव्यशुद्धभावैः स्मर्तव्यश्चात्मवित्तमैः अनेकमार्गकर्ता च नानाविधगतिप्रदः पुरुषः सकलाधारः शतवेकनिलयात्मभुः सर्वध्येयो योगगम्यो भक्त्याग्राह्य सुरप्रियः जन्मादिसार्थककृतिर्लीलाकर्ता पतिः सताम् आदिकर्ता तत्त्वकर्ता सर्वकर्ता विशारदः नानावतारकर्ता च ब्रह्माविर्भावकारणं दशलीलाविनोदी च नानासृष्टिप्रवर्तकः अनेककल्पकर्ता च सर्वदोषविवर्जितः तृतीयस्कन्धनामानि सर्गलीला वैराग्यहेतुस्तीर्थात्मा सर्वतीर्थफलप्रदः तीर्थशुद्धैकविलयः स्वमार्गपरिशोषकपोषकः तीर्थकीर्तिर्भक्तगम्यो भक्तानुशयकार्यकृत् भक्ततुल्य सर्वतुल्यः स्वेच्छा सर्वप्रवर्तकः गुणातीतो नवद्यात्मा सर्गलीला प्रवर्तकः साक्षात् सर्वजगत्कर्ता महदादिप्रवर्तकः माया प्रवर्तकः साक्षी मायारतिविवर्धनः आकाशात्मा चतुर्धा भूतभावनः रजः प्रवर्तको ब्रह्मा मरीच्यादि पितामहः वेदकर्ता यज्ञकर्ता सर्वकर्ता मितात्मकः